सावन माह में हनुमान जी का दिव्य मंत्र 11 बार भी सुन लिया तो शत्रु का जीवन नरक हो जाएगा। ऐसे तो सावन का पावन महीना भगवान शिव का महीना माना जाता है भक्तों, लेकिन शास्त्रों के अनुसार हनुमान जी भगवान शिव जी का 11वां रुद्र अवतार है। हनुमान जी के जन्म को लेकर कहा जाता है कि जब विष्णु जी ने धर्म की स्थापना के लिए इस धरती पर प्रभु श्री राम के रूप में जन्म लिया, तब भगवान शिव ने प्रभु श्री राम को मदद करने के लिए हनुमान जी के रूप में अवतार लिया था। दूसरी ओर राजा केसरी अपनी पत्नी अंजना के साथ तपस्या कर रहे थे। इस तपस्या का दृश्य देख भगवान शिव प्रसन्न हो उठे और उन दोनों से मनचाहा वर मांगने को कहा। शिव जी की बात से माता अंजना खुश हो गई और उनसे कहा कि मुझे एक ऐसा पुत्र प्राप्त हो जो बल में रुद्र की तरह बली, गति में वायु के तरह गतिमान और बुद्धि में गणपति के समान तेजस्वी हो। माता अंजना की ये बात सुनकर शिवजी ने अपनी रौद्र शक्ति के अंश को पवन देव के रूप में यज्ञ कुंड में अर्पित कर दिया। बाद में यही शक्ति माता अंजना के गर्भ में प्रविष्ट हुई। फिर हनुमान जी का जन्म हुआ था। इसलिए सावन महीने में भगवान हनुमान जी की पूजा का विशेष महत्व है भक्तों। स्कंद पुराण के अनुसार मंगलवार, शनिवार या सावन माह में नित्य दिन हनुमान जी के इस दिव्य मंत्र का जाप करने या उच्चारण पाठ को श्रवण करने वाले भक्तों के जीवन से हर तरह के कष्ट दूर हो जाते हैं, हर तरह की बीमारियां दूर हो जाती हैं, मानसिक और शारीरिक रूप से मजबूती मिलती है। हनुमान जी की कृपा से कामकाज में आ रही रुकावटें दूर हो जाती हैं, सोचे हुए काम पूरे होने लगते हैं, बुद्धि और वैभव बढ़ता है। साथ ही उन सभी शत्रुओं का जीवन नरक तुल्य हो जाएगा जो शत्रु आपको हमेशा दुख देने के लिए तैयार रहता है। अगर आप भी किसी दुष्ट पापी शत्रु द्वारा दी गई प्रताड़ना से दुखी हैं, तो हनुमान जी के इस प्रभावशाली दिव्य मंत्र उच्चारण पाठ को सुनते समय शत्रुओं से मुक्ति और मनोवांछित फल प्रदान करने की विनती हनुमान जी से करते हुए संख्या के अनुसार मंत्र उच्चारण पाठ को पूरा 108 बार जरूर सुने। रुद्र रूप हनुमान जी आपके जीवन से सभी शत्रुओं को शीघ्र दूर करके आपकी सभी मनोकामनाएं पूर्ण करना प्रारंभ कर देंगे भक्तों, क्योंकि हनुमान जी का ये बहुत ही प्रभावशाली और चमत्कारी मंत्र है। सच्ची श्रद्धा भाव से पूरा श्रवण करें। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा।
हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा।
हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा।
हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा।
हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा।
हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा।
हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा।
हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा।
हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीषुणोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः। नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा।
हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः ॐ नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः ॐ नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः ॐ नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः ॐ नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः ॐ नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः ॐ नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः ॐ नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः ॐ नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः ॐ नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः ॐ नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा।
हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा।
हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः ॐ नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः ॐ नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः ॐ नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः ॐ नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः ॐ नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः ॐ नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः ॐ नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः ॐ नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः ॐ नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। हनुमानञ्जनीशुनोर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोऽमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः ॐ नमो हनुमते रुद्रावताराय पच्चवदनाय पूर्वमुखे सकलशत्रुसंहारकाय रामदूताय स्वाहा। अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें।
दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को खुशहाल बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करते हुए ईश्वर पर भरोसा रखें और जब भी मौका मिले चिंता से मुक्त होकर मंत्र उच्चारण पाठ को पूरा जरूर सुने। हनुमान जी आपको शत्रुओं से मुक्त करके आपकी सभी मनोकामनाओं की पूर्ति शीघ्र करेंगे भक्तों।